नमः पार्वतीपतये हर हर महादेव मृत्युञ्जय महादेव त्राहि मां शरणागतौ। जन्ममृत्युजराव्याधिपीडितं कर्मबन्धने नमः। सम्भवाय च मयोभवाय च नमः। शङ्कराय च महेश्वराय च नमः। शिवाय च शिवतराय च नमस्ते रुद्र। ॐ केशवाय नमः स्वाहा। नारायणाय नमः स्वाहा। माधवाय नमः स्वाहा। गोविन्दाय नमः। संरक्षालनं पवित्रस्तो वैष्णव्यो सुवितर्भव रसवद्वनामचित्रेण पवित्रेण शौचसरस्मवेदसुते पवित्रपदे पवित्रभूतश्रुतकामः वनयतश्चेयम्। ॐ सुमुखशेखदन्तश्च कपिलोपचकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतृगणः दीक्षो बालचन्द्रो गजाननः द्वादशेतानामानि अपणे शृणुयात् वैवधिहारं वैवाहे च प्रवेशयन्तकमितः संग्रामे सङ्कटे सेवा विघ्नतसन्नजाते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याय सर्वविघ्नवसान्तविशदासदामोचितो यः सुरासुरे सर्वविघ्नरतस्मै गणाधिपते नमः। सुरमङ्गलमाङ्गल्ये शिवे सर्वासाधिकै शरण्ये त्र्यम्बके गौरी नारायण नमोस्तुते। सर्वदा सर्वकार्येषु नास्ते मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय स्तनोरि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीबले स्मरामि लाभतेषां ज्योतेषां कुततेषां पराजयो येषामिन्दिवरस्यामहृदयस्थो जनार्दन यत्र योगेश्वरः कृष्णपादो धनुधरा तथा श्रीभुजोर्वते ध्रुवा नीतिर्मतिर्मम सर्वे स्वारम्भकार्येषु कृष्णिभुवनेश्वरा देवादिसन्तनाशुद्धिं ब्रह्मेशानजनार्दन विनायकं कुटुम्बानो ब्रह्म विष्णु महेश्वरा सरस्वतीं प्रणम्यादौ सर्वकार्यादशदयनन्तान्तकोटिकोटि नमस्कारं समर्पयामि प्रार्थयामि नमः करोमि। विष्णुर्विष्णुर्विष्णुः त्र्यम्बकभगवतो महापुरुषस्य विष्णुराज्ञा वर्तमानसदस्य ब्रह्मणो द्वितीयपरादेशवारागल्पे सप्तमे वैवस्वन्मन्त्राष्टामे कलियुगे कलिपुतमचरणभगतमोचजम्बूदीपे रामक्षेत्रे परशुरामसमयचण्डकानन्दे गोदावर्यः पश्चिमदिग्भागस्य अस्मिन् वर्तमाने सिद्धार्थे नाम संवत्सरवरद उत्तरायणे महामङ्गलप्रथमासानां पुण्यभद्राधिकमासे पुण्यभद्राधिकमासे शुभमासे शुभभाग्य शुभऋतौ शुभासरान्विताय शुभदिवसनक्षर शुभराशे स्थितश्रीचन्द्रे शुभराशे तस्य सूर्ये शुभराशे तस्य देवराजगुरु श्रेष्ठग्रहे स्थानं सूर्यमं ग्रह गुणविशेषायां शुभ पुण्य दधौ। गोत्रोत्पन्नहं नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नहं रामसदेव यादव नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नहं दिनेश बीडवागर नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नहं आसिम भट्टाचार्य चार्जी नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नहं राजीव राय नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नहं उत्तमचन्द्रदेव नाम्ने यजमानस्य शाण्डिल्यगोत्रोत्पन्नं गोविन्दस्वामी नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं देवल राजा रागिनी वासुदोष नाम्ने यजमानस्य आशुतो अध्यर्षि गोत्रोत्पन्नहं गोपालदासः नाम्ने यजमानस्य मित्तल गोत्रोत्पन्नः नवनीतकुमार नाम्ने यजमानस्य मधुगल्या गोत्रोत्पन्नहं पलाशमारिक नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नहं सुधीर दाता नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नः मुकेश खरवार नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नः विवेक इन्दूलकर नाम्ने यजमानस्य सवर्ण गोत्रोत्पन्नहं शैलेन्द्र बेबी तिवारी तिवारी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न प्रसाद विश्वनाथ भागीरी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न चंद्रकला पटेल नाम्ने यजमानस्य सन्धूदस्या गोत्रोत्पन्नं लक्ष्मीनारायण मोहन्ती नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न मंजूराणी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं ज्ञानेश्वर सखाराम थोम्बारे नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं पंकज कुमार विश्वकर्मा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न दिलीप कृष्ण चक्रवर्ती नाम्ने यजमानस्य अंग्रेज गोत्रोत्पन्नः ज्योत्सना अनुराग अभिषेक नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नः जय कुमार रामेश भाई नाम्ने यजमानस्य तस्य टोटा गुल्या गोत्रोत्पन्नहं गगनसूर्य नाम्ने यजमानस्य नमो विलमिने च कवचने च नमो वर्मिणे च वरोधने च नमः श्रुतायुधशयनाय च नमो द्वन्द्व्याय च हनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं त्रिजन्मपापसंहारं बिलुपत्रं शिवार्पणं दर्शनं बिलुपत्रं च स्पर्शनं पापनाशनं घोरपापसंहारं बिलुपत्रं शिवार्पणं दर्शनं बिलुपत्रं च स्पर्शनं पापनाशन घोरपापसंहारं बिल्वपत्रं शिवार्पणं साम्ब सदा शिवाय नमः। बिल्वपत्राणि मर्पयामि। नमो बिल्मिने च कवचने च नमो वरमणे च वरूतने च नमः श्रुतायुधसेनाय च नमो दुन्दुभ्याय च हनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं साम्ब सदा शिवाय नमः। श्री इन्द्रेश्वराय नमः। बिल्वपत्राणि अर्पयामि। सहितस्य पुरोच्चरसङ्कल्पनाम्ने यजमानस्य टोटाकुल्या गोत्रोत्पन्नं गगनसूर्यनाम्ने यजमानस्य कारिमेरा गोत्रोत्पन्नं कोटलूरी वेङ्कटा सत्यनारायण नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं सीता ठाकुर नाम्ने यजमानस्य मित्तल गोत्रोत्पन्नं नवनीत कुमार नाम्ने यजमानस्य अध्यर्षि गोत्रोत्पन्नं गोपाल सह नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं भगवर सिंह बालू सिंह राजपुरोहित नाम्ने यजमानस्य अत्रि गोत्रोत्पन्नं संजय नारायण कुलकर्णी नाम्ने यजमानस्य सहितस्य कश्यप गोत्रोत्पन्नं सुनीता दास नाम्ने यजमाने कश्यप गोत्रोत्पन्नं चंद्रकला पटेल नाम्ने यजमाने कश्यप गोत्रोत्पन्नं अखिल दिलीप कसर नाम्ने यजमाने कश्यप गोत्रोत्पन्नं पारस जगदीश यादव नाम्ने यजमाने कश्यप गोत्रोत्पन्नं उमिता भट्टाचार्य नाम्ने यजमाने शाण्डिल्य गोत्रोत्पन्नं गोविंदा स्वामी नाम्ने यजमानस्य सवारणा गोत्रोत्पन्नं देवाप्रिया गंगोपाध्याय नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं सपना सक्सेना नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं असीम भट्टाचार्य नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं अजीव राय नाम्ने यजमानस्य वशिष्ठ गोत्रोत्पन्नं विनाश सारंगी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं विपुल कुमार रति लाल वारिया नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं ज्ञानेश्वर सखाराम थोम्बारे नाम्ने यजमानस्य। ॐ नमो विलमिने च कवचने च नमो वरमिने च वरोतिने च नमः धृताय दशयनाय च नमो दन्तव्याय च अनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं साम्ब सदाशिवाय नमः। बिल्वपत्रणम् अर्पणं करिष्ये। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं नमो विलमिने च कवचने च नमो वरमिणे च वरोतिने च नमः धृतायुधसेनाय च नमो दुन्दुभ्याय च हरण्याय च साम्ब सदाशिवाय नमः। बिल्वपत्राणिम् अर्पयामि। साम्ब सदाशिवाय नमः। इन्द्रेश्वराय नमः। बिल्वपत्राणिम् अर्पयामि। दुग्धार्पणं पूर्वोच्चृतसङ्कल्पितनाम्ने यजमानस्य तस्य कर्मणा साङ्गदा सिद्ध्यर्थं श्री इन्द्रेश्वर महादेव प्रीत्यर्थं प्रसन्नता सिद्ध्यर्थं कश्यप गोत्रोत्पन्नहम् अखिल दिलीप कसर नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहम् कश्यप गोत्रोत्पन्नहं चंद्रकला पटेल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न नवनीत चंद्रार्य नाम्ने यजमानस्य कश्यप गोत्रोत्पन्न मधुमिता भट्टाचार्य नाम्ने यजमानस्य भवर कश्यप गोत्रोत्पन्नहं मधुमिता भट्टाचार्य नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं भवरसिंह बालुसिंह राजपुरोहित नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं कसुप खन्ना एम साहिल नाम्ने यजमानस्य माली गोत्रोत्पन्नहम् अमनदीप सिंह नाम्ने यजमान कश्यप गोत्रोत्पन्नहं रामकृष्ण नाम्ने यजमान कश्यप गोत्रोत्पन्नं पूजा कुमारी नाम्ने यजमान कश्यप गोत्रोत्पन्नहं सत्यनारायण संजय नारायण कुलकर्णी नाम्ने यजमान कश्यप गोत्रोत्पन्न उत्तम चंद्र देव नाम्ने यजमान कश्यप गोत्रोत्पन्नहं पंकज कुमार विश्वकर्मा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहम् असीम भट्टाचार्य नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं हंसराज श्रीमती मुस्कान कुमारी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं सपना सक्सेना नाम्ने यजमानस्य ऋषि गोत्रोत्पन्नं गोपाल साहा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं पवन कुमार सिंह नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं मनोहर चरा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं पारस जगदीश यादव नाम्ने यजमानस्य कसब गोट्टा नाम्ने गोत्रोत्पन्नहं ऋणु मंडल सुमित दास रविता मंडल सविता मंडल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं चित्रा जायसवाल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं प्रिया सरकार नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं दिलीप राजा रागिणी देवी व्यासदोष नाम्ने यजमानस्य अंग्रीश गोत्रोत्पन्नहं जोस्यना अनुराग अभिषेक नाम्ने यजमानस्य वशिष्ठ गोत्रोत्पन्नहं अविनाश सारंगी नाम्ने यजमानस्य वाल्मीकि गोत्रोत्पन्नहं हीरक सरकार नाम्ने यजमानस्य शिव गोत्रोत्पन्नहं सुप्रीता तरफदेर नाम्ने यजमानस्य शाण्डिल्य गोत्रोत्पन्नहं। दिव्येन्दु मुन्ना नाम्ने यजमानस्य शाण्डिल्यगोत्रोत्पन्नहं गोविन्दस्वामी नाम्ने यजमानस्य पयर्पणं करिष्ये। पयः पृथिव्यां पयोऽधिकपयो दिव्यन्तरिक्षे पयोधाः पयस्पतेः प्रतिसह सन्तु मह्यं पयसो रूपं जग्नमादग्नो रूपं कर्गन्धूनि सोमस्वरूपं वाजिनभू सोमस्वरूपमानिच्छा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न दारुक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु साम्ब सदाशिवाय नमः। इन्द्रेश्वराय नमः। पयर्पणं करिष्ये। ॐ पञ्चदिह सरस्वतीमपि यन्ति सद्रोतसः सरस्वतीरुपञ्चदासो देशे भवसरित साम्ब सदाशिवाय नमः। इन्द्रेश्वराय नमः। पयः स्नानं समर्पयामि। पयसो रूपं जग्नवादग्नो रूपं कर्गन्धूनि सोमस्वरूपं वाजिनगो सोमस्वरूपमामिच्छा साम्ब सदाशिवाय नमः। पयर्पणं करिष्ये। अथ गङ्गाजलर्पणं। गङ्गाजलर्पणं नाम्ने यजमानस्य अद्य पुरुषप्रतिभं ग्रहगुणसदनुशिष्टायां शुभपुण्यर्थो गोत्रोत्पन्नं नाम्ने यजमानस्य कल्पस्य गोत्रोत्पन्नं रविप्रकाश नाम्ने यजमानस्य गोत्रोत्पन्नं सुजितकुमार रविप्रकाश चौहान नाम्ने यजमान कश्यप गोत्रोत्पन्नं चन्द्रकला पटेल नाम्ने यजमानस्य सहितस्य कस्य कच्छ गोत्रोत्पन्नं अजय वर्मा शर्मा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं ललित कामद नाम्ने यजमान कश्यप गोत्रोत्पन्नं राकेश कुमार नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रिया सरकार नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं ध्रुव चटर्जी नाम्ने यजमान कश्यप गोत्रोत्पन्नं संतोष गणपत खडेकर नाम्ने यजमान कश्यप गोत्रोत्पन्नं वीरेंद्र सिंह रावत नाम्ने यजमान संडिल गोत्रोत्पन्नं विपिन कुमार नाम्ने यजमान हिरण गोटिया गोत्रोत्पन्नं पेनी अग्रवाल नाम्ने यजमान करिमेला गोत्रोत्पन्नं पेटू पोटलूरी वेंकटा सत्यनारायण नाम्ने यजमानस्य कलम्ब गोत्रोत्पन्नं संजय महादेव भूवत नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं वेदोव्रतमण्डल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं विनोद कुमार मोदी नाम्ने यजमानस्य शान्ति गोत्रोत्पन्नं प्रमोद ठाकुर नाम्ने यजमान कश्यप गोत्रोत्पन्नं पवन चौहान नाम्ने यजमानस्य सहितस्य कश्यप गोत्रोत्पन्नं भरत सक्सेना नाम्ने यजमानस्य अनिमन गोत्रोत्पन्नं ईशानी देश नाम्ने यजमानस्य अलिमन गोत्रोत्पन्नं पल्लवी मजू मदारनगु नाम्ने यजमानस्य अलिमन गोत्रोत्पन्नं राजू तालुक सेन नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं प्रदीप कुमार बसु नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं मितु कुमार सिंह नाम्ने यजमानस्य गोयल गोत्रोत्पन्नं विभा अग्रवाल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रभा लामा नाम्ने यजमान गौतम गोत्रोत्पन्नं शीतल ठाकुर नाम्ने यजमानस्य नायक गोत्रोत्पन्नं जूनू दास नाम्ने यजमान क्षत्रिय गोत्रोत्पन्नं चंदन रोय नाम्ने यजमान कश्यप गोत्रोत्पन्नं कल्पना दत्ता राम हरिजन नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रसाद विश्वनाथ फागरी नाम्ने यजमान कश्यप गोत्रोत्पन्नं जय गारकेल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं बबन भाई तुकाराम मोरे नाम्ने यजमान आदित्य गोत्रोत्पन्नं सुशील नायक नाम्ने यजमान राठौर गोत्रोत्पन्नं प्रताप सिंह नाम्ने यजमानस्य कासयप गोत्रोत्पन्नं कुबेर सिंह नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं बसवराज कल्लूर नाम्ने यजमानस्य आद्य ऋषि गोत्रोत्पन्नं गोपाल साहा नाम्ने यजमानस्य ला गुरुवार नाम गोत्रोत्पन्नं भोला महतो नाम्ने यजमानस्य काशी गोत्रोत्पन्नं अनिल मांझी नाम्ने यजमान काश्यप गोत्रोत्पन्नं शांतिनु सुरेखा तोकटे नाम्ने यजमानस्य स्योरा न दलाल धनखड़ गोत्रोत्पन्नं जयंत निधि दिव्या सुनीता प्रकाशक नाम्ने यजमानस्य लेवानोला गोत्रोत्पन्नं कुरलेवार नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं अजय पटेल नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं सप्तदीप बसु नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं राजीव राय नाम्ने यजमान कश्यप गोत्रोत्पन्नं राजीव लोचन नायक नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं विनत मिथल बार्जना नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नोऽहम्। कश्यप गोत्रोत्पन्नहम असीम भट्टाचार्य नामने यजमान च वासिष्ठ गोत्रोत्पन्नम सुषमा उपनामने यजमान च वशिष्ठ गोत्रोत्पन्न और शंकर पांडे नामने यजमान च कश्यप गोत्रोत्पन्नहम वंदना सिंधे नामने यजमान च वसी शतगोत्रोत्पन्नहम पार्सम सोनी नामने यजमान च गर्ग गोत्रोत्पन्नम नागेश कुमार नामने यजमान कश्यप गोत्रोत्पन्न उत्तम चंद्रदेत देव नामने यजमान वेत्स्या गोत्रोत्पन्नहम कणिक चड्डा नामने यजमान कश्यप गोत्रोत्पन्नहम राजेश भौमिक नामने यजमान कश्यप गोत्रोत्पन्नम राधिका सुखिना नामने यजमानस्य शाण्डिल्य गोत्रोत्पन्नं रविशंकर कुमार नामने यजमानस्य कश्यप गोत्रोत्पन्नं उर्वशी नामने यजमानस्य कश्यप गोत्रोत्पन्न रामदेव यादव नामने यजमानस्य शाण्डिल्य गोत्रोत्पन्न मणि राणे नामने यजमानस्य कश्यप गोत्रोत्पन्नं कर्मराज मिगी नामने यजमानस्य कश्यप गोत्रोत्पन्नं कमलजिगर बकुल भाई गणात्रा नामने यजमानस्य कश्यप गोत्रोत्पन्नं रामास्य गोत्रोत् नामने यजमानस्य कश्यप गोत्रोत्पन्न राम रोपा कुशवाहा नामने यजमानस्य कश्यप गोत्रोत्पन्नं कश्यप गोत्रोत्पन्न पुलकुमार रतिलाल भारिया नामने यजमानस्य कश्यप गोत्रोत्पन्न आनंद स्वामी नामने यजमानस्य कश्यप गोत्रोत्पन्न आदेश गजानन नामने यजमानस्य कश्यप गोत्रोत्पन्नं कुलदीप नामने यजमानस्य कश्यप गोत्रोत्पन्न मंजू रानी नामने यजमानस्य कश्यप गोत्रोत्पन्नं अनिल कुमार रावत गाँव कावानल पोस्ट कावाकोल नवादा विहार नामने यजमानस्य भारद्वाज गोत्रोत्पन्न अस्मिन् ठाकुर नामने यजमानस्य कश्यप गोत्रोत्पन्नं सुनील परशुराम पवार नामने यजमानस्य हिरणवाल गोत्रोत्पन्न सतीश कुमार नामने यजमानस्य कश्यप गोत्र हिरणवाल गोत्रोत्पन्नं सतीश कुमार नामने यजमानस्य कश्यप गोत्रोत्पन्न मनोज कुमार बार्णवाल नामने यजमानस्य कश्यप गोत्रोत्पन्नं अमरेन्द्र कुमार दास नामने यजमानस्य कश्यप गोत्रोत्पन्न अमित उपा नामने यजमानस्य सहितस्य कश्यप गोत्रोत्पन्नं सागर मंडल नामने यजमानस्य भरद्वाज गोत्रोत्पन्न सुधर दत्त नामने यजमानस्य कश्यप गोत्रोत्पन्न भावेश पवार नामने यजमान कश्यप गोत्रोत्पन्न मनोहर अचरा नामने यजमान कश्यप गोत्रोत्पन्न मुकेश कुमार नामने यजमान कश्यप गोत्रोत्पन्न अमोल अरुण येंडे नामने यजमान कश्यप गोत्रोत्पन्न मुकेश कुमार चौरसिया नामने यजमान कश्यप गोत्रोत्पन्न रविंद्र कुमार परमार नामने यजमान कश्यप गोत्रोत्पन्न संजय कुमार नामने यजमान कश्यप गोत्रोत्पन्न नीरज जायसवाल नामने यजमान कश्यप गोत्रोत्पन्न मुकेश खरवार नामने यजमान कश्यप गोत्रोत्पन्न मधुस कृष्णा नामने यजमान कश्यप गोत्रोत्पन्न रविंद्र केशोरे मेढे नामने यजमान शाण्डिल्य गोत्रोत्पन्न गोविंदा स्वामी नामने यजमान कश्यप गोत्रोत्पन्न अयुर शोभा सहन सदानंद पाटिल नामने यजमानस्य गौतम गोत्रोत्पन्न सप्तदीप बसु नामने यजमानस्य कश्यप गोत्रोत्पन्न बबलू शर्मा छाया देवी आर्यन अनिश उदय अंकित शिवम दासी माँ दासिनी नामने यजमानस्य अनिली मानु गोत्रु गोत्रोत्पन्न उत्तम डे नामने यजमान कश्यप गोत्रोत्पन्न नवीन शिखर सिंह नामने यजमानस्य कश्यप गोत्रोत्पन्न डिम्पल के सोनी नामने यजमान कश्यप गोत्रोत्पन्न वरमोत्रा गोत्रोत्पन्न सुरेश कुमार नामने यजमानस्य कश्यप गोत्रोत्पन्न निर्मल सिक लीगर नामने यजमानस्य बखेरवाल पंचोली गोत्रोत्पन्न घनश्याम शर्मा नामने यजमानस्य बखरीवाल पंचोली गोत्रोत्पन्न घनश्याम शर्मा नामने यजमानस्य गौतमगा गोत्रोत्पन्न सोपान घोष नामने यजमानस्य इंग्लिश गोत्रोत्पन्न जोशन अनुराग अभिषेक नामने यजमान कश्यप गोत्रोत्पन्न नीतू नामने यजमानस्य कश्यप गोत्रोत्पन्न नैनेश एक पटेल नामने यजमानस्य कश्यप गोत्रोत्पन्न ध्रुवराज चटर्जी नामने यजमानस्य कश्यप गोत्रोत्पन्न पंकज कुमार विश्वकर्मा नामने यजमानस्य तस्य सावर्णा गोत्रोत्पन्न अलक निरंजन सुजाता नागमेश नामने यजमानस्य कश्यप गोत्रोत्पन्न गोपाल पांडे नामने यजमानस्य तल गोत्रोत्पन्न मेरा बेटा सोहम अग्रवाल नामने यजमानस्य कश्यप गोत्रोत्पन्न परेशनाथ सिन्हा नामने यजमानस्य नागेश्वर गोत्रोत्पन्न समीर राणा गोत्रोत्पन्न नामने यजमानस्य शाण्डिल्य गोत्रोत्पन्न दिव्येन्दु मन्ना नामने यजमानस्य कश्यप गोत्रोत्पन्न ईश्वर आनंदनिप्पा हृदपद नामने यजमान शाण्डिल्य गोत्रोत्पन्न अंजलि भट्टाचार्य नामने यजमानस्य कश्यप गोत्रोत्पन्न पायल तालुकदार नामने यजमानस्य कश्यप गोत्रोत्पन्न नवीन चंद्र आर्य नामने यजमानस्य कश्यप गोत्रोत्पन्न तरुणदास नामने यजमानस्य कश्यप गोत्रोत्पन्न तरुणदास नामने यजमानस्य कश्यप गोत्रोत्पन्न धर्मवीर शर्मा नामने यजमानस्य भारद्वाज गोत्रोत्पन्न विवेक इंदुलकर नामने यजमानस्य कश्यप गोत्रोत्पन्नं दिलीप राजा रागिणी देवी असुतोष नामने यजमानस्य भारद्वाज गोत्रोत्पन्नं स्वरूपवती माधव सिंह राणा। नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं दिलीप चटर्जी नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं वीरेन्द्र प्रसाद नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं गुरुस्मता बेहरा नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं दिनेश वीरवाडकर नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं प्रभात पटनायक कर्क राशि नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं विश्वनाथ जी नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं दत्तात्रेय दादा साहेब महारगुडे नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नः कश्यपगोत्रोत्पन्नः मनीषा नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं नवनीत कपूर नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं दौलतनाथ गोस्वामी नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं देवेंद्र कुमार पांडे नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं दीपक कुमार नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं धीरज सुरेश पाटिल नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं एन पांडे नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं कमला देवी नाम्ने यजमानस्य वासगोत्रोत्पन्नं रघुनाथ चम्पतिरय नाम्ने यजमानस्य सवर्णगोत्रोत्पन्नं शैलेन्द्र देवी तिवारी नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं विनोद कुमार नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं रामचंद्र सेठी नाम्ने यजमानस्य मोडगोली गोत्रोत्पन्नं भास्कर दासगुप्ता नाम्ने यजमानस्य टोटाकुल्या गोत्रोत्पन्नं गगन सूर्य नाम्ने यजमानस्य मित्तल गोत्रोत्पन्नं नवनीत कुमार नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं ज्ञानेश्वर सखाराम कुंभारे नाम्ने यजमानस्य अत्रि गोत्रोत्पन्नं संजय नारायण कुलकर्णी नाम्ने यजमानस्य छदेया गोत्रोत्पन्नं छटराम निजवार वेंकटेश नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं कमल राणा नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं प्रवीण कुमार श्रीवास्तव नाम्ने यजमानस्य जमदवनी गोत्रोत्पन्नं वीरेंद्र सुरेश राणे नाम्ने यजमानस्य कश्यपगोत्रोत्पन्नं पूनम दयाम नाम्ने यजमानस्य जामदग्नि गोत्रोत्पन्नं अरविंद शिवाजी पेंडसे नाम्ने यजमानस्य शम्भुलस्य गोत्रोत्पन्नं लक्ष्मीनारायण मोहंती नाम्ने यजमानस्य दवहिर अकुरुंजी कृष्णा गोत्रोत्पन्नं सोमंत काना कमुर नाम्ने यजमानस्य चंद्रकुला गोत्रोत्पन्नं राडी रघुबाबू नाम्ने यजमानस्य नंदी गोत्रोत्पन्नं चनप्पा महादेव जगम नाम्ने यजमानस्य अत्रि गोत्रोत्पन्नं अंस स्नेहा जग्गी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रदीप कुमार अंबालाल पटेल नाम्ने यजमानस्य सांडिल्य गोत्रोत्पन्नं अमीय सार्वनिक प्रामाणिक नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं मधुमिता भट्टाचार्य नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं भंवरसिंह बालूसिंह राजपुरोहित नाम्ने यजमान अध्यर्षि गोत्रोत्पन्नं गोपालदास सह नाम्ने यजमानस्य सांडिल्य गोत्रोत्पन्नं गोविंद स्वामी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं गौतम गोत्रोत्पन्नं स्मिता मिश्रा नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रकाश राजन नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं सुब्रह्मण्यम पद्मनाभ सेठी नाम्ने यजमानस्य क्षत्रिय गोत्रोत्पन्नं चंदन रॉय नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं कल्याणी श्रीनिवास नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं कल्याणी श्रीनिवास नाम्ने यजमानस्य गर्ग गोत्रोत्पन्नं वाणी चक्रवार नाम्ने यजमानस्य वशिष्ठ गोत्रोत्पन्नं अविनाश सारंगी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं गावे टप्पा रमेश नाम्ने यजमानस्य सवर्णा गोत्रोत्पन्नं देवाप्रिया गंगोपाध्याय नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं अखिल दिलीप कसर नाम्ने यजमानस्य सावर्णा गोत्रोत्पन्नं अलख निरंजन सुजाता राघवेश नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं दिलीप राजा रागिणी देवी आशुतोष नाम्ने यजमानस्य महर्षि वाल्मीकि गोत्रोत्पन्नं सागर मदन नाग नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं पवन कुमार सिंह नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं राम सिंह नाम्ने यजमानस्य चंडिल गोत्रोत्पन्नं अरुण कुमार तिवारी नाम्ने यजमानस्य कसव गोट्टा गोत्रोत्पन्नं अरुण मंडल सुमित दास अबिता मंडल नाम्ने यजमानस्य सत्री गोत्रोत्पन्नं संजय नारायण कुलकर्णी नाम्ने यजमानस्य गोत्रोत्पन्नं हरिओम पांडे सह परिवार नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं सुधाकर कामत नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं चंद्रकला पटेल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं पारस जगदीश यादव नाम्ने यजमानस्य गौतम गोत्रोत्पन्न अश्विन मानजी भाई राठौर नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं परेशनाथ सिंह नाम्ने यजमानस्य अध्यर्षि गोत्रोत्पन्नं गोपाल सहा नाम्ने यजमानस्य गोल गोत्रोत्पन्नं सुनीत महाजन नाम्ने यजमानस्य पेड़ी पल्ली गोत्रोत्पन्नः येली शेट्टी चंद्रकंथ नाम्ने यजमानस्य वशिष्ठ गोत्रोत्पन्नं परेश सवाईकर नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं सप्तदीप वसुको नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं चंद्रप्रकाश फरियाग नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं मुक्तिप्रदास नाम्ने यजमानस्य करिमेला गोत्रोत्पन्नं टोटलूरी वेंकटा सत्यनारायण नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं जय प्रकाश सविता सोनी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रिया सरकार नाम्ने यजमानस्य। गङ्गाजलार्पणम्। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ॐ नमो विलमिने च कवचने च नमो वरमिणे च वरोतने च नमः श्रुतायुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च। ॐ जयधरधानि प्रचरन्ति खङ्गिनः तेखाकुसहस्रयोजने मधन्वानि तन्मसि। जयधरधानि प्रचरन्ति त्रिकास्थानि खङ्गिनः तेखाकुसहस्रयोजने मधन्वानि तन्मसि। नमो विलमिने च कवचने च नमो वरमिणे च वरोचने च नमः सुरायुधसेनाय च नमो दुन्दुभ्याय च हनन्याय च। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं श्रीजन्मपापसंहारं बिल्वपत्रं शिवार्पणम्। तस्य गोत्रोत्पन्नहं अरं पुष्पार्पणं गोत्रोत्पन्नहं नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नहं जयप्रकाश पिता सोनी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रिया सरकार नाम्ने यजमानस्य गर्ग गोत्रोत्पन्नम् एक गर्ग नाम्ने यजमानस्य सुपारणा गोत्रोत्पन्नहं देवप्रिया गङ्गोपाध्याय नाम्ने यजमानस्य कसव गोट्टा गोत्रोत्पन्नं रुमण्डल सुविदास रुबिता मण्डल नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं प्रिया सरकार नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं भुवनसिंह भानुसिंह राजपुरोहित नाम्ने यजमान गौतम गोत्रोत्पन्नं शीतल ठाकुर नाम्ने यजमानस्य एङ्ग्रेज गोत्रोत्पन्नहं ज्योत्सना अनुराग अभिषेक नाम्ने यजमानस्य भारद्वाज गोत्रोत्पन्नं कल्याणी श्रीनिवास नाम्ने यजमानस्य गौतम गोत्रोत्पन्नं शीतल ठाकुर नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं पंकज कुमार सुकर्मा नाम्ने यजमानस्य अत्रि गोत्रोत्पन्नं संजय नारायण कुलकर्णी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं दिलीप राजा रागिणी देव सुरोज नाम्ने यजमानस्य दीर्षि गोत्रोत्पन्नं गोपाल साहा नाम्ने यजमानस्य वशिष्ठ गोत्रोत्पन्नं विनाश सारंगी नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं सपना सक्सेना नाम्ने यजमानस्य कश्यप गोत्रोत्पन्नं खुशबू खन्ना एम साहिल नाम्ने यजमान कश्यप गोत्रोत्पन्नं चंद्रकला पटेल नाम्ने यजमान वाल्मीकि गोत्रोत्पन्न हिरक सरकार नाम्ने यजमान सांडिल्य गोत्रोत्पन्नं गोविंदा स्वामी नाम्ने यजमान मधुस्मिता गोत्रोत्पन्नं नाम्ने यजमानस्य सहितस्य कौशिक गोत्रोत्पन्न योगिनी किरण नाम्ने यजमान स्वामी न गौतम कोशिका गोत्रोत्पन्नं आदेश रेणा नाम्ने यजमानस्य पुष्पर्पणं नवोकदेः प्रतिमोदपं पशुपतेः प्रसुपतेः यद्वायुवचर्वैर्विरुधः पारैक्णवः पुष्पर्पणं ॐ जावोकदेः पुरवाजाता देवे भद्रयुगं पुरामणेन पुरुणमहगुं सतन्धामानि सप्तचो काण्डात् काण्डात् परोहन्ति परुकः परुकपरेवानो दूर्वे प्रथमसहस्रेण सतेन च। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणम् अर्पणं मोखदेः प्रतिमोदतपं पशुपतेः प्रचोपतेः यथायुवचर्वैर्विरुधः पारैक्णवः पयः पृथिव्यां पयो गदिः पयो दिव्यन्तरिक्षे पयोदाः वयस्पतेः वृततः सन्तु मह्यं। जयतीर्थानि प्रचरन्ति श्रीकास्तानि खङ्गिनः तेकाकुसहस्रयोजने वधन्वानि तन्मसि। नमस्ते रुद्रमन्यमुदोदे नमः बाहुभ्यामृतये नमः जातय दृष्टिपातनो लघुरापापघासने दयानन्दमागन्दमयागरजन्ताविटापसे